नर्मदाष्टकम्। सबिन्दुसिन्धुसुस्खलत्तरङ्गभङ्गरञ्जितं द्विषत्सु पापजातजातकारिवारि संयुतं कृतान्तदूतकालभूत भीतिहारिवर्मदे त्वदीयपादपङ्कजं नमामि देवि नर्मदे। त्वदम्बुलीनदीनमीनदिव्यसम्प्रदायकं कलौ मलौघभारहारि सर्वतीर्थनायकं सुमच्छकच्छनक्रचक्रवाक चक्रसर्मदे त्वदीयपादपङ्कजं नमामि देवि नर्मदे। महागभीरनीरपूरपापधूतभूतलं नमत्समस्तपातकारिदारितापदाचलं जगल्लये महाभये मृकण्डुसूनुहर्म्यदे त्वदीयपादपङ्कजं नमामि देवि नर्मदे। गतं तदैव मे भयं त्वदम्बुवीक्षितं यदा मृकण्डुसूनुशौनकासुरारिसेवितं सदा पुनर्भवाब्धिजन्मसम्भवादि दुःखवर्मदे त्वदीयपादपङ्कजं नमामि देवि नर्मदे। अलक्ष्य लक्ष्य किन्न राम रामरादिपूजितं सुलक्ष्य नीरतीरधीरपक्षिलक्षपूजितं वसिष्ठशिष्टपिप्पलादि कर्दमादिशर्मदे त्वदीयपादपङ्कजं नमामि देवि नर्मदे। सनत्कुमारनाचिकेतकस्य पात्रिषट्पदैः धृतं स्वकीयमानसौघनारदादि षट्पदैः रवीन्दुरन्ति देव देवराजकर्म शर्मदे त्वदीयपादपङ्कजं नमामि देवि नर्मदे। अलक्षलक्षलक्षपापलक्षसारसायुधं ततस्तु जीवजन्तु तं तु भुक्तिमुक्तिदायकं विरिञ्चि विष्णुशङ्कर स्वकीयधामवर्मदे त्वदीयपादपङ्कजं नमामि देवि नर्मदे। अहो धृतं स्वनं श्रुतं महेशकेशजातटे किरातसूतबाडबेषु पण्डिते शठे नटे दुरन्तपापतापहारि सर्वजन्तु शर्मदे त्वदीयपादपङ्कजं नमामि देवि नर्मदे। इदं तु नर्मदाष्टकं त्रिकालमेव ये सदा पठन्ति ते निरन्तरं न यान्ति दुर्गतिं कदा। सुलभ्य देहदुर्लभं महेशधाम गौरवं पुनर्भवा नरा न वै विलोकयन्ति रौरवम्। इति श्रीमदादिशङ्कराचार्यविरचित नर्मदाष्टकम्।